सर्वनाम शब्दाः पुल्लिंग शब्दाः दकारान्तः सर्वनाम तद शब्दः सहा तौ ते प्रथमा तं तौ तान् द्वितीया तेन ताभ्यां तैः तृतीया तस्मै ताभ्यां तेभ्यः चतुर्थी तस्मात् ताभ्यां तेभ्यः पंचमी तस्य तयोः तेषां षष्ठी तस्मिन् तयोः तेषु सप्तमी। दकारान्तः सर्वनाम एतत् शब्दः एषः एतौ एते प्रथमा एतम् एतौ एतान् द्वितीया एतेन एताभ्याम् एतैः तृतीया एतस्मै एताभ्याम् एतेभ्यः चतुर्थी एतस्मात् एताभ्याम् एतेभ्यः पंचमी एतस्य एतयोः एतेषां षष्ठी एतस्मिन् एतयोः एतेषु सप्तमी। मकारान्तः सर्वनाम किं शब्दः कः कौ के प्रथमा कं कौ कान् द्वितीया केन काभ्यां कैः तृतीया कस्मै काभ्यां केभ्यः चतुर्थी कस्मात् काभ्यां केभ्यः पंचमी कस्य कयोः केषां षष्ठी कस्मिन् कयोः केषु सप्तमी। स्त्रीलिंग शब्दाः दकारान्तः सर्वनाम तद शब्दः सा ते ताः प्रथमा तां ते ताः द्वितीया तया ताभ्यां ताभिः तृतीया तस्यै ताभ्यां ताभ्यः चतुर्थी तस्याः ताभ्यां ताभ्यः पंचमी तस्याः तयोः तासां षष्ठी तस्यां तयोः तासु सप्तमी। दकारान्तः सर्वनाम एतद् शब्दः एषा एते एताः प्रथमा एताम् एते एताः द्वितीया एतया एताभ्याम् एताभिः तृतीया एतस्यै एताभ्याम् एताभ्यः चतुर्थी एतस्याः एताभ्याम् एताभ्यः पंचमी एतस्याः एतयोः एतासां षष्ठी एतस्याम् एतयोः एतासु सप्तमी। मकारान्तः सर्वनाम किं शब्दः का के काः प्रथमा कां के काः द्वितीया कया काभ्यां काभिः तृतीया कस्यै काभ्यां काभ्यः चतुर्थी कस्याः काभ्यां काभ्यः पंचमी कस्याः कयोः कासां षष्ठी कस्यां कयोः कासु सप्तमी। नपुंसकलिंग शब्दाः दकारान्तः सर्वनाम तद शब्दः तत् ते तानि प्रथमा तत् ते तानि द्वितीया तेन ताभ्यां तैः तृतीया तस्मै ताभ्यां तेभ्यः चतुर्थी तस्मात् ताभ्यां तेभ्यः पंचमी तस्य तयोः तेषां षष्ठी तस्मिन् तयोः तेषु सप्तमी। दकारान्तः सर्वनाम एतत् शब्दः एतत् एते एतानि प्रथमा एतत् एते एतानि द्वितीया एतेन एताभ्याम् एतैः तृतीया एतस्मै एताभ्याम् एतेभ्यः चतुर्थी एतस्मात् एताभ्याम् एतेभ्यः पंचमी एतस्य एतयोः एतेषां षष्ठी एतस्मिन् एतयोः एतेषु सप्तमी। मकारान्तः सर्वनाम किं शब्दः किं के कानि प्रथमा किं के कानि द्वितीया केन काभ्यां कैः तृतीया कस्मै काभ्यां केभ्यः चतुर्थी कस्मात् काभ्यां केभ्यः पंचमी कस्य कयोः
केषां षष्ठी कस्मिन् कयोः केषु सप्तमी। दकारान्तः सर्वनाम अस्मत् शब्दः। अहम् आवां वयं प्रथमा मां मा आवां नौ अस्मान् नः द्वितीया मया आवाभ्याम् अस्माभिः तृतीया मह्यं मे आवाभ्यां नौ अस्मभ्यं नः चतुर्थी मत् आवाभ्याम् अस्मत् पंचमी मम मे आवयोः नौ अस्माकं नः षष्ठी मयि आवयोः अस्मासु सप्तमी। दकारान्तः सर्वनाम युष्मत् शब्दः। त्वं युवां यूयं प्रथमा त्वां त्वा युवां वां युष्मान् वः द्वितीया त्वया युवाभ्यां युष्माभिः तृतीया तुभ्यं ते युवाभ्यां वां युष्मभ्यं वः चतुर्थी त्वत् युवाभ्यां युष्मत् पंचमी तव ते युवयोः वां युष्माकं वः षष्ठी त्वयि युवयोः युष्मासु सप्तमी।